शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद् विदित्वा विमुच्येत पुरुषः प्राकृतैः गुणैः। ज्ञानं निःश्रेयस अर्थाय पुरुषस्य आत्मदर्शनं यद् आहुः वर्णये तत्ते हृदयग्रन्थि भेदनम्। अनादिः आत्मा पुरुषः निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितम्। स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छया एव उपगताम् अभ्यपद्यत लीलया। गुणैः विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया। एवं पर अभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैः आत्मनि मन्यते। तदस्य संसृतिः बन्धः पारतन्त्र्यं च तत्कृतं भवति अकर्तुः ईशस्य साक्षिणः निर्वृतात्मनः। कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिः उवाच प्रकृतेः पुरुषस्य अपि लक्षणं पुरुषोत्तमा ब्रूहि कारणयोः अस्य सद् असत् च यद् आत्मकम्। श्रीभगवान् उवाच यत् तत् त्रिगुणम् अव्यक्तं नित्यं सद् असद् आत्मकं। प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत्। पञ्चभिः पञ्चभिः ब्रह्म चतुर्भिः दशभिः तथा। एतत्
चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्च एव भूः आपः अग्निः मरुत् नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दश श्रोत्रं त्वक् दृक् रसन नासिकाः वाक्करौ चरणौ मेढ्रं पायुः दशम उच्यते मनः बुद्धिः अहङ्कारः चित्तम् इति अन्तरात्मकं चतुर्धा लक्ष्यते भेदः वृत्त्या लक्षणरूपया एतावान् एव संख्यातः ब्रह्मणः सगुणस्य सन्निवेशः मया प्रोक्तः यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालम् एके यतो भयम् अहङ्कार विमूढस्य कर्तुः प्रकृतिम् ईयुषः प्रकृतेः गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इति उपलक्षितः अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेति येष सत्त्वानां भगवान् आत्ममायया दैवात् क्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सा असूत महत् तत्त्वं हिरण्मयं विश्वम् आत्मगतं व्यञ्जन् कूटस्थः जगदङ्कुरः स्वतेजसा अपिपत् तीव्रम् आत्मप्रस्वापनं तमः यत् तत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यद् आहुः वासुदेव आख्यं चित्तं तत् महद् आत्मकं स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः वृत्तिभिः लक्षणं प्रोक्तं यथा अपां प्रकृतिः परा महत्तत्त्वाद् विकुर्वाणाद् भगवद्वीर्यसम्भवात् क्रियाशक्तिः अहङ्कारः त्रिविधः समपद्यत वैकारिकः तैजसः च तामसः च यतो भवः मनसः च इन्द्रियाणां च भूतानां महताम् अपि सहस्रशिरसं साक्षाद् यम् अनन्तं प्रचक्षते संकर्षणाख्यं पुरुषं भूत इन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं च इति लक्षणं शान्त घोर विमूढत्वम् इति वा स्याद् अहङ्कृतेः वैकारिकाद् विकुर्वाणाद् मनः तत्त्वम् अजायत यत् संकल्प विकल्पाभ्यां वर्तते कामसम्भवः यद् विदुः अर्हि अनिरुद्धाख्यं ऋषिकाणाम् अधीश्वरं शारद इन्दीवर श्यामं सम्राध्यं योगिभिः शनैः तैजसात् तु विकुर्वाणात् बुद्धितत्त्वम् अभूत् सति द्रव्यस्फुरण विज्ञानम् इन्द्रियाणाम् अनुग्रहः संशयः अथ विपर्य असो
निश्चयः स्मृतिः एव च स्वाप इति उच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानि इन्द्रियाणि एव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेः विज्ञानशक्तिता तामसात् च विकुर्वाणात् भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत् तस्मात् नभः श्रोत्रं तु शब्दगम् अर्थ आश्रयत्वं शब्दस्य द्रष्टुः लिङ्गत्वम् एव च तन्मात्रत्वं च नभसः लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिः अन्तरम् एव च प्राण इन्द्रिय आत्मधिष्ण्यत्वं नभसः वृत्तिलक्षणं नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शः अभवत् ततः वायुः त्वक् स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यम् उष्णत्वम् एव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्व इन्द्रियाणाम् आत्मत्वं वायोः कर्म अभिलक्षणं वायोः च स्पर्श तन्मात्राद् रूप दैव ईरितात् अभूत् समुत्थितं ततः तेजः चक्षु रूप उपलम्भनं द्रव्य आकृतित्वं गुणता व्यक्ति संस्थात्वम् एव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानमदनं हिममर्दनं तेजसः वृत्तयः तु एताः शोषणं क्षुत्रिडेव च रूपमात्राद् विकुर्वाणात् तेजसः दैवचोदितात् रसमात्रम् अभूत् तस्माद् अम्भः जिह्वा रसग्रहः कषायः मधुरः तिक्तः कट्वम्ल इति न एकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणन आप्यायन उन्दनं ताप अपनोदः भूयः त्वम् अम्भसः वृत्तयः तु इमाः रसमात्राद् विकुर्वाणाद् अम्भसो दैवचोदितात् गन्धमात्रम् अभूत् तस्मात् पृथिवी ग्राणस्तु गन्धगः करम्भ पूति सौरभ्य शान्त उग्र अम्लादिभिः पृथक् द्रव्य अवयव वैषम्याद् गन्ध एको विभिद्यते भावनं ब्रह्मणः स्थानं धारणं सद्विशेषणं सर्वसत्त्व गुणः उद्भेदः पृथिवी वृत्तिलक्षणं नभो गुणविशेषः अर्थः यस्य तत् श्रोत्रम् उच्यते वायोः गुणविशेषः अर्थः यस्य तत् स्पर्शनं विदुः तेजो गुणविशेषः अर्थः यस्य तत् चक्षुः उच्यते अम्भो गुणविशेषः अर्थः
यस्य तद् रसनं विदुः भूमेर्गुणविशेषः अर्थः यस्य स घ्राण उच्यते परस्य दृश्यते धर्मः हि अपरस्मिन् समन्वयात् अतः विशेषः भावानां भूमौ एव उपलक्ष्यते एतानि असंहत्य यदा महदादीनि सप्त वै कालकर्म गुणोपेतः जगदादिः उपाविशत् ततः तेन अनुविद्धेभ्यो युक्तेभ्यो अण्डम् अचेतनम् उत्थितं पुरुषः यस्मात् उदतिष्ठद् असौ विराट् एतद् अण्डं विशेषाख्यं क्रमवृद्धैः दशोत्तरैः तोयादिभिः परिवृतं प्रधानेन आवृतैः बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयाद् अण्डकोशाद् उत्थाय सलिलेशयात् तमाविश्य महादेवः बहुधा निर्बिभेदखम् निरभिद्यत अस्य प्रथमं मुखं वाणी ततो अभवत् वाण्या वह्निः अथः नासे प्राणः अतः घ्राण एतयोः घ्राणाद् वायुः अभिद्येताम् अक्षिणी चक्षुः एतयोः तस्मात् सूर्यः व्यभिद्येताम् कर्णौ श्रोत्रं ततो दिशः निर्बिभेद विराजः त्वक् रोम श्मश्वादयः ततः तत ओषधयः च आसन् शिश्नं निर्बिभिदे ततः रेतः तस्माद् आप आसन् निरभिद्यत वैगुदं गुदाद् अपानः अपानात् च मृत्युः लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिः ताभ्यां ततो हरिः नाड्योऽस्य निरभिद्यन्त ताभ्यो लोहितम् आभृतम् नद्यः ततः समभवन् उदरं निरभिद्यत क्षुत्पिपासे ततः स्यातां समुद्रः तु एतयोः अभूत् अथ अस्य हृदयं भिन्नं हृदयात् मन उत्थितम् मनसः चन्द्रमा जातः बुद्धिः बुद्धेः गिरां पतिः अहङ्कारः ततः रुद्रः चित्तं चैत्यः ततः अभवत् एते हि अभ्युत्थिता देवा न एव अस्य उत्थापने अशकन् पुनः आविविशुः खानि तम् उत्थापयितुं क्रमात् वह्निः वाचा मुखं भेजे न उदतिष्ठत् तदा विराट् घ्राणेन नासिके वायुः न उदतिष्ठत् तदा विराट् अक्षिणी चक्षुषा आदित्यः न उदतिष्ठद् तदा विराट् श्रोत्रेण कर्णौ च दिशः न उदतिष्ठद् तदा विराट्
त्वचं रोमभिः ओषध्यः न उदतिष्ठद् तदा विराट् रेतसा शिश्नम् आपस्तु न उदतिष्ठद् तदा विराट् गुदं मृत्युः अपानेन न उदतिष्ठद् तदा विराट् हस्तौ इन्द्रो बलेन एव न उदतिष्ठद् तदा विराट् विष्णुः गति एव चरणौ न उदतिष्ठद् तदा विराट् नाडीः नद्यः लोहितेन न उदतिष्ठद् तदा विराट् क्षुत्रिभ्याम् उदरं सिन्धुः न उदतिष्ठद् तदा विराट् हृदयं मनसा चन्द्रः न उदतिष्ठद् तदा विराट् बुद्ध्या ब्रह्मापि हृदयं न उदतिष्ठत तदा विराट् रुद्रः अभिमत्या हृदयं न उदतिष्ठत् तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद् यदा विराट् तदा एव पुरुषः सलिलात् उदतिष्ठत यथा प्रसुप्तं पुरुषं प्राण इन्द्रिय मनः धियः प्रभवन्ति विना येन न उत्थापयितुम् ओजसा तम् अस्मिन् प्रत्यग् आत्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्य आत्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुवर्णयेतत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगतामभ्यपद्यत लीलया गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया एवं पराभिद्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परं देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तमा ब्रूहि कारणयोरस्य सदसच्च यदात्मकम् श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं
नित्ययुक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दशश्रोत्रं त्वदृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते मनोबुद्धिरहङ्कारश्चित्तं इत्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्यालक्षणरूपया एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्यः सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया दैवात् क्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्तवीर्यं सासूत महत्तत्त्वं हिरण्मयं विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रमात्मप्रस्वापनं तमः यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकं स्वच्छत्वमविकारित्वं शान्तत्वमिति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा महत्तत्त्वाद्विकुर्वाणाद् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारस्त्रिविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि सहस्रशिरसं साक्षाद्यमनन्तं प्रचक्षते सङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वमिति वा स्यादहङ्कृतेः वैकारिकाद्विकुर्वाणान्मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुह्यनिरुद्धाख्यं हृषीकाणामधीश्वरं शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः तैजसात्तु विकुर्वाणाद् बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः संशयोऽथ विपर्यासो निश्चयस्मृतिरेव च स्वापयित्युच्यते बुद्धेर्लक्षणं वृत्तितः पृथक् तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्ति
शक्तिर्बुद्धेर्विज्ञानशक्तिता तामसाच्च विकुर्वाणाद् भगवद्वीर्यचोदितात् शब्दमात्रमभूत् तस्मान्नभश्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नभसो वृत्तिलक्षणं नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुस्त्वक्स्पर्शस्य च संग्रहः मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोः कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्राद्रूपं दैवेरितादभूत् समुत्थितं ततस्तेजश्चक्षु रूपोपलम्भनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानमदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुतृडेव च रूपमात्राद्विकुर्वाणात् तेजसो दैवचोदितात् रसमात्रमभूत् तस्मादम्भो जिह्वारसग्रहः कषायो मधुरस्तिक्तः कट्वं लयिति नैकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वमम्भसो वृत्तयस्त्विमाः रसमात्राद्विकुर्वाणादम्भसो दैवचोदितात् गन्धमात्रमभूत् तस्मात् पृथ्वी घ्राणस्तु गन्धगः करम्भपूतिसौरभ्य शान्तोग्राम्लादिभिः पृथक् द्रव्यावयववैषम्याद्गन्धयेको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्छक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य सघ्राण उच्यते परस्य दृश्यते धर्मो ह्यपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्त वै कालकर्मगुणोपेतो जगदादिरुपाविशत् ततस्तेनानुविद्धेभ्यो युक्तेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्मादुदतिष्ठादसौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशादुत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्बिभेदखम्
निरभिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावन्निरथो नासे प्राणोतो घ्राणयेतयोः घ्राणाद्वायुरभिद्येतामक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येतां कर्णौ श्रोत्रं ततो दिशः निर्बिभेदविराजस्त्वग्रोमश्मश्रुवादयस्ततः तत ओषधयश्चासन् शिष्णं निर्बिभिदे ततः रेतस्तस्मादाप आसन्निरभिद्यत वै गुदं गुदादपानोपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततस्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्योऽस्य निरभिद्यन्त ताभ्यो लोहितमाभृतं नद्यस्ततसमभवन्नुदरं निरभिद्यत क्षुत्पिपासे ततस्यातां समुद्रस्त्वेतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यस्ततोऽभवत् एते ह्यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुखानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्नमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षुत्रिभ्यामुदरं सिन्धोर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विना येन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।